ओम मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु स्वार्थिकप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तमे पाठे वयं तत्र सर्वादौ अषडक्षाशितङ्वलङ्करमालं पुरुषाद्युत्रपदात् खः इति सूत्रविषये पठितवन्तः। तत्र अस्य सूत्रस्य यद्यपि अर्थः अस्माभिः विगते पाठे दृष्टः आसीत्, गतपाठे तु अस्माभिः अस्य उदाहरणानि दृष्टानि। अडक्षीणो मन्त्रः नैव षडक्षीणो मन्त्रः द्वाभ्यां कृतः इत्यर्थः तस्य भवति इति अस्माभिः पठितं। तदनन्तरम् आशिता गावः अस्मिन् इति आशितङ्गवीनम् अरण्यम् इति द्वितीयः प्रयोगः आशितङ्गवीनम् इति पठितः। तदनन्तरं प्रकृते मुमागमः अपि भवति इत्यस्मिन् विषये अपि अस्माभिः किञ्चित् दृष्टम्। अलङ्कर्मणे अलङ्कर्मीणः इति अग्रे उदाहरणं दृष्टं। तथैव अलम्पुरुषीणः ईश्वराधीनः इति तत्र उदाहरणानि दृष्टानि। तदनन्तरं तत्र मूले एव उक्तं यत् अयङ्खः नित्यः वर्तते, नाम नित्यतया प्रवर्तते इति। कुतः उत्तरसूत्रे विभाषा ग्रहणात् इति। तदनन्तरं तत्र भाष्यकारस्य परिगणनं पुरस्कृत्य तत्र उक्तं यत् अन्येपि केचित् स्वार्थिकाः प्रत्ययाः नित्यम् इष्यन्ते, नाम केचन अन्येपि प्रत्ययाः वर्तन्ते स्वार्थिकाः, ये तावत् नित्यतया इष्यन्ते इति। तत्र तमवादयः प्राक्कनः नाम तेषां नाम ते के इति तेषां परिगणनं कृतं। ज्ञादयः प्राग्मुनः, आमादयः प्राङ्ञटः, बृहति जात्यन्ताः समासान्ताश्च इति भाष्यं, नाम भाष्ये उक्तं वर्तते एवं रीत्या। अतः तदनन्तरं तत्र अग्रे अस्माभिः सूत्रं पठितम् विभाषाञ्चैरदिक्स्त्रियां। वस्तुतः इदं सूत्रम् अधुना अस्माभिः पठ्यमानं वर्तते। अस्य सूत्रस्य तत्र कश्चन भागः अस्माभिः गतपाठे पठितः। आम्, सूत्रार्थः दृष्टः, कानिचन उदाहरणानि च अस्य सूत्रस्य अस्माभिः तत्र साधितानि। तत्र अधिकवृत्तेः अञ्चत्यन्तात् प्रातिपदिकात् खः स्याद् वा स्वार्थे इति तत्र पठितं। तेन रूपद्वयम् अत्र सिद्धं। खप्रत्ययान्तं प्राचीनं तद्भिन्नं प्राक् इति। ततः प्रत्यकप्राचीनम्, अवाक् अवाचीनम्, अर्वाक् अर्वाचीनम् इत्यपि उदाहरणं दृष्टम्। अर्वन्तम् अञ्चति इति अर्वाक् अथवा अर्वाचीनम्। तत्र अमरकोशस्य पङ्क्तिः अपि दत्ता यत् अर्वाक् शब्दस्य एते अन्येपि पर्यायाः शब्दाः भवन्ति, अथवा अर्वाक् शब्दस्य अर्थं भवन्तः अमरकोशात् इतोपि स्फुटतया ज्ञातुं प्रभवन्ति इति एतदर्थं तत्र तस्य अर्वाक् पदयुक्तस्य वाक्यस्य अमरकोशस्य अपि तत्र मूले उद्धृतम् अस्माभिः दृष्टं। तदनन्तरं तत्र प्रत्युदाहरणचर्चा अस्माभिः आरब्धा आसीत्। प्रथमं प्रत्युदाहरणमादाय तत्र इदानीं चर्चनीयं वर्तते प्राची दिगिति। तत्र कश्चन विचारः, कश्चन पक्षः अस्माभिरपि गतदिवसे उपस्थापितः, परन्तु तत्र अद्य अस्माभिः पुनः विचारः कर्तव्यः वर्तते। तत्र विचारं विधाय वयम् अग्रे गमिष्यामः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तत्र उपस्थितविशेष्यलिङ्गत्यागे मानाभावात् प्राचीनाः आम्राः, प्राचीना वाटी, प्राचीनं वनम् इति भवति इत्याहुः। अर्वन्तम् अञ्चति इति वक्ष्यन् अर्वच्छब्दं विवृणोति निकृष्टेति अमरवाक्यमिदम् इति एतावान् भागः व्याख्यायाः अपि अस्माभिः
गतपाठे स्पृष्टः, अर्थात् इमाः गतपाठे अन्ते प्रवृत्ताः, गतपाठस्य अन्ते प्रवृत्ताः व्याख्यागतपङ्क्तयः भवन्ति इति। अस्मिन्नेव क्रमे तदेव अग्रे अस्माभिः पठनीयं वर्तते। तत्र यथा प्रत्युदाहरणे अस्माभिः चर्चा आरब्धा एव आसीत्, यत् अधिक् स्त्रियाम् इति कुतः उच्यमानं वर्तते। तत्र प्रत्युदाहृतं प्राचीदिक् उदीचीदिक् इति कथयति, लिङ्गविशिष्टपरिभाषया प्राप्तिः इति, नाम प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषया अत्र प्राप्तिः भवति। एवं खलु खप्रत्ययस्य कस्मात् स्त्रीलिङ्गे विद्यमानात् प्राची इति शब्दात्। तर्हि स्त्रीत्वबोधकदिग्वाचकात् तु तत्र अयं खप्रत्ययः न भवति, यतः सूत्रे एव प्रतिषेधः उक्तः वर्तते अधिक् स्त्रियाम् इति वचनेन। अतः प्राची दिक् या वर्तते, उदीची दिक् या वर्तते, तत्र एतेभ्यः दिग्वाचिभ्यः तत्र खप्रत्ययः न भवति, यतोहि स्त्रीलिङ्गे एते शब्दाः वर्तन्ते अतः। एवं खलु। अन्यथा अत्रापि तत्र प्राचीना दिक् अथवा तदेव उदीच शब्दविषये अपि साधितं खलु। नैव, उदीच इत्यत्र तु उदाहरणं न साधितं। प्राक् प्राचीनं प्रत्यक् प्रतीचीनम् अवाचीनम् उदक् उदीचीनम् इति तु न साधितं खलु। अर्वन्तम् अर्वाक् अर्वाचीनम् इति इमानि तु साधितानि, परन्तु तत्र उदक् इत्यस्य उदाहरणं न दत्तं, तर्हि तस्य उदाहरणं न सम्भवेत् वा इति उदीचीनम् इत्यस्मिन् अर्थे। मूले न दत्तम् इत्येव अहं पश्यन् अस्मि। प्राचीनं प्रतीचीनम् अवाचीनम् अर्वाचीनम् इति एतावन्ति इमानि एव उदाहरणानि तत्र प्रदत्तानि वर्तन्ते। ततः यदि उदक् शब्दात् अथवा उदच्च शब्दात् खप्रत्ययः न भवति, परन्तु सूत्रेण किमुच्यते, अधिक् स्त्रीवृत्तेः अञ्चत्यन्तात् प्रातिपदिकात्। स्त्रीलिङ्गे तादृशं स्त्रीलिङ्गे विद्यमानः शब्दः सः दिग्वाचकः न स्यात्, तद्भिन्नार्थे तद्भिन्नलिङ्गे एव स्यात् इति भावः। एवं खलु। तर्हि यथा प्राक् प्रत्यक् अवाक् इत्यादयः वर्तन्ते, तद्वत् किम् उदक् इति न स्यात् वा? एवं खलु। एतेन एव विचारेण च, नाम एतत् प्रत्युदाहरणविचारपुरस्सरञ्च अस्माकं प्रकृते अस्य प्रकरणस्य, नाम तद्धितेषु स्वार्थिकप्रकरणस्य अस्य अष्टमस्य पाठस्यापि आरम्भः अत्र जातो भवति। समीचीनं। तर्हि प्रकृते तदेव इदानीं सर्वेषां नाम सिद्धानां दिग्वाचकशब्दानाम् उदाहरणमत्र प्रदत्तमेव वर्तते। तथापि उदक् इति तत्र अस्तातिप्रत्ययान्तं यद् अव्ययं भवति, उत्तरदिगर्थे, देशार्थे, कालार्थे च भवति। तस्मात् तस्य उदाहरणम् अत्र कुतः न प्रदत्तं, यतः तस्य अञ्चूत्रपदत्वं तु तस्यापि सम्भवत्येव खलु। अपि च अव्ययत्वात् तस्य नाम उदच् इत्यस्य कोशेषु अव्ययत्वेनापि दृश्यते। अतः तथा चेत् स्त्रीभिन्नरूपं तस्यापि भवति, अतः उदीचीनम् इति रूपमपि भवेत् इति भाति। अस्तु, भवतु नाम। परन्तु प्रकृते यदि अधिक् स्त्रियाम् इति नोच्येत, तर्हि प्राची उदीची इति आभ्यां तत्र खप्रत्ययः स्यात् इत्येव खलु उच्यते। तर्हि प्राची ख, प्राची ईन, प्राचीन, तर्हि प्राच् ईन एवं किल। कुत्वादिकं तु न भविष्यति, यतोहि पदत्वस्य भत्वेन बाधः वर्तते। तर्हि स्त्रीलिङ्गे विद्यमानेभ्यः प्राची उदीची इत्येतेभ्यः अपि
यदि खप् प्रत्ययः कृतः तर्हि प्राचीनः उदीचीनः इत्यादयः प्रयोगाः सिद्ध्येयुः खलु, ये च अस्माभिः पूर्वं साधिताः वा न वा? एवं किल? किञ्च तत्र सूत्रार्थे उक्तम् अधिक्स्त्रीवृत्तेः अञ्चन्त्यन्तात् प्रातिपदिकात्। तत्र दिग्वाचकः एव न भवतु सः स्त्रीलिङ्गे विद्यमानः इति न, यतोहि तत्र कर्मधारयः अस्माभिः आश्रितः वर्तते। अधिक्स्त्रियाम् इति कर्मधारयो नञि तत्पुरुषः इति तत्र उक्तं वर्तते। एवं किल? कथमस्य विग्रहः कृतः आसीत्? दिक् च एषा स्त्री च, दिक् च एषा स्त्री च दिक्स्त्री वा न? अतः एव अयमर्थः अस्माभिः ज्ञातः खलु, नाम अञ्चूत्रपददिग्वाचकशब्दः यदि स्त्रीलिङ्गवाचकः न भवेत्, स्त्रीलिङ्गवाचकात् भिन्नवाचकः भवेत्, तदा विकल्पेन प्रत्ययः भवति। आं तर्हि प्राचीनं प्रतीचीनम् इत्यत्र नपुंसकलिङ्गे विद्यमानस्य कस्यचित् वाचकत्वेन एते यदा भवन्ति तदा एव खप् प्रत्ययः। स्त्रीलिङ्गस्य कस्यचित् वाचकत्वेन स्त्रीलिङ्गे यदा प्रयुज्यन्ते तदा अत्र खप् प्रत्ययः न इति, एतदर्थमेव अधिक्स्त्रियाम् इति प्रकृते निषेधः आरब्धः इति मत्वा एव अत्र अस्माभिः समन्वयनं कर्तव्यं भवेत्। तथैव च अस्ति, तथैव च अस्ति। ईषद्भ्रमः भवति अत्र, परन्तु चिन्तनं यदि सूक्ष्मतया अत्र कृतं भवति तर्हि विषयः स्पष्टतां गच्छति। भवतु, अग्रिमं प्रत्युदाहरणं पश्यामः। किं कथयति? दिग्ग्रहणं किमिति मूले प्राचीना ब्राह्मणी इति खलु तत्र उदाहृतं। तत्र प्रश्नस्य आशयं बोधयन्नस्ति व्याख्याता। कथयति अस्त्रियाम् इति एतावता एव प्राचीदिग् इत्यत्र अतिप्रसङ्गनिरासात्, नाम प्राची इत्यत्र तन्नाम स्त्रीलिङ्गे विद्यमानात् प्रत्ययः न भवति, अतः खप् प्रत्ययस्य अतिप्रसङ्गः अत्र न भवति, तस्य खप् प्रत्ययस्य निरासः भवति, अर्थात् निवारणं भवति निरासात्। किं तेन इति प्रश्नः। अतः तेन नाम तत्र दिग्ग्रहणेन किं, दिग्ग्रहणं कुतः क्रियते? तथा न सत्यम् अस्त्रियाम् इत्यस्य इति वचनेन एव तत्र नाम स्त्रीलिङ्गात् विद्यमानस्य तत्र खप् प्रत्ययस्य निवारणं भविष्यति। परन्तु तत्र दिग्ग्रहणस्य अपेक्षा वर्तते। कुतः अपेक्षा वर्तते? कथयति अव्याप्तिपरिहारार्थम् इत्यतः यत्र खप् प्रत्ययः अपेक्षितः वर्तते स्त्रीलिङ्गे अपि तत्रापि भवतु, तत्रापि निषेधः न भवेत्, तत्रापि लक्षणस्य अर्थात् अस्य सूत्रस्य अव्याप्तिः न स्यात्, अर्थात् अप्रवृत्तिः न स्यात्, व्याप्तिरेव स्यात्, अर्थात् प्रवृत्तिरेव स्यात्। अतः तत्परिहारार्थम् अर्थात् तस्य परिहारं कर्तुं तत्र उदाह्रियते प्राचीना ब्राह्मणी इति। तत्र तदेव कथयति, नाम अत्र ब्राह्मणी इत्यस्य विशेषणत्वेन प्राचीना इति प्रयुज्यते। स्त्रीलिङ्गे अस्ति, अत्रापि खप् प्रत्ययः अपेक्षितः, परन्तु दिग्वाचकः शब्दः नास्ति एषः तु कस्याश्चित् ब्राह्मण्याः विशेषणभूतः शब्दः वर्तते। तदेव अग्रे कथयन्नस्ति, नेयं दिग्रूपा स्त्री, एषा दिग्रूपा स्त्री नास्ति, किन्तु तद्भिन्ना स्त्री इति खो भवत्येव इति भावः, परन्तु दिग्भिन्ना स्त्री एषा वर्तते। दिक्शब्दोऽपि स्त्रीलिङ्गे वर्तते, परन्तु एषः शब्दः तु स्त्रीलिङ्गः नास्ति, अतः खो भवत्येव, नाम खप् प्रत्ययः अत्र भवत्येव इति भावः। समीचीनम्। ततः कथयति स्त्रीग्रहणं किम्? एवं खलु दिग्ग्रहणम् इत्यस्य विषयः उक्तः।
अधिक्स्त्रियाम् इत्यस्य विषयः उक्तः। स्त्रीग्रहणं किं कथयति? अदिशीत्य नाम अदिशि इत्यतावता एव प्राचीना ब्राह्मणिः इत्यत्र अव्याप्तिनिरासात् प्रश्नः वा न वा? अधिक्स्त्रियाम् इत्युक्तं खलु, स्त्रीग्रहणमेव कुतः कर्तव्यं? ब्राह्मणी इत्यादिषु अर्थे न, ब्राह्मण्याः अर्थे प्राचीना इत्यादिषु प्राच् इत्यस्मात् ख प्रत्ययः खलु अपेक्षितः। तर्हि तत्र स्त्रीग्रहणं कर्तव्यमेव इति अपेक्षा अस्ति वा? अदिशि इत्येव उच्यताम्। विभाषाञ्चेरदिक्स्त्रियाम् इति कृतं वर्तते। विभाषाञ्चेरदिशि एतावदेव उच्यताम्, अथवा विभाषाञ्चेरदिक् इत्येतावदेव उच्यताम् इति कृत्वा प्रश्नः उत्पद्यते। कथयति? इदमपि अव्याप्तिपरिहारार्थम् इत्यतः आह प्राचीनं ग्रामादाम्राः इति। ग्रामात् प्राचीनम् आम्राः वर्तन्ते, अत्रापि प्रयोगः अपेक्षितः। कथयति? स्त्रीग्रहणं कृतं कुतः इत्यस्य खलु अयं विचारः प्रचरति। तदेव अग्रे कथयति। स्थानिवत्सूत्रे अयं प्रयोगः स्थितः। स्थानिवदादेशो नर्विधौ इत्यत्र भाष्यकारेण अयं प्रयोगः कृतः वर्तते। कः? प्राचीनं ग्रामात् आम्राः, अथवा आम्रा ये सन्ति ते ग्रामात् प्राचीनं वर्तन्ते इति भावः। तर्हि कथं प्राचीनम् इति प्रयोगः? कथयति? अत्र प्राच्यां दिशि इत्यर्थे लुप्त अस्तात्यन्ता प्रागिति प्रकृतिः। नाम प्राच्यां दिशि इत्यस्मिन् अर्थे लुप्त अस्तात्यन्ता, नाम अस्ताति प्रत्ययः लुप्तः यस्याः, तादृशी नाम प्रागिति प्रकृतिः, नाम प्राच् इति वस्तुतः मूलतः अत्र प्रकृतिः भवति। कथयति? स च अव्ययत्वात्, नाम प्राक् इति विभक्तिकार्यं कृत्वा प्राक् इति लभ्यते, यद्यपि प्राच् इत्येव तत्र मूलशब्दः भवति। एवं खलु? तर्हि अत्र कथयति? स च अव्ययत्वात् अस्त्री इति खो भवत्येव इति भावः। नाम तद् प्राच् इति यद् वर्तते तद् स्त्रीलिङ्गे नास्ति, अव्ययत्वं तस्य वर्तते, अतः एतेषाम् अव्ययत्वमपि अस्ति इत्युक्तमेव। खो भवत्येव अर्थात् खप्रत्ययः तत्र भवत्येव इति भावः। यदि तु स्त्रीग्रहणं न क्रियेत तर्हि स्त्रीलिङ्गवाचकः सः दिक्शब्दः, क्षन्तव्यः, सः दिक्शब्दः तर्हि स्त्रीलिङ्गे वा भवतु नपुंसकलिङ्गे वा भवतु यस्मिन् कस्मिन् वा लिङ्गे भवतु तत्र खप्रत्ययस्य उत्पत्तिः एव न भवति स्म। तेन महाभाष्ये कृतः यः प्रयोगः प्राचीनं ग्रामादाम्राः, तत्र प्राचीनम् इति यद् अव्ययत्वात् खप्रत्ययः साधितः वर्तते, नाम अव्ययात् खप्रत्ययः यः साधितः वर्तते, तस्य खप्रत्ययान्तस्य प्राचीनम् इत्येतस्य सिद्धिः न स्यात्। समीचीनम्। अग्रे अस्मिन् सूत्रे तावत् एतावानेव विशेषः अत्र भवति। इदानीम् अग्रे अत्र अग्रिमं सूत्रम् उच्यते, तच्च अस्माभिः पठ्यते। अग्रे सूत्रं वर्तते जात्यन्ताच्छबन्धुनी इति। सम्यक्। अत्र जात्यन्तात् इति एकं पदं भवति, पञ्चम्यन्तम् इदं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। द्वितीयं पदं भवति छः, छ इति। तस्य अत्र नाम विभक्तेः लोपः जातः भवति। व्याख्याता कथयति छति, छति इति न छेति इति तत्र कर्तव्यं। छेति लुप्तप्रथमाकं, नाम छ इति यः प्रत्ययः वर्तते सः प्रत्ययः लुप्तप्रथमाकः प्रत्ययः वर्तते। समीचीनं।
कथयति जातिशब्दान्तात् प्रातिपदिकात् नाम अर्थः कथयिष्यते अग्रे, परन्तु ततः तृतीयः शब्दः कः अत्र वर्तते अथवा तृतीयं पदं किं वर्तते इति चेत् बन्धुनि। तत्र मूलशब्दः कः बन्धु, तस्य नपुंसकलिङ्गे तत्र सप्तमी विभक्तेः एकवचने अयं प्रयोगः भवति। समीचीनं। ततः प्रकृते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च महाविभाषा, एते सर्वेपि अनुवर्तन्ते। महाविभाषा नाम समर्थानां प्रथमाद्वा इत्यत्र वा इति। समीचीनं। व्याख्याता सूत्रार्थं कथयन्नस्ति, पश्यामः। कथयति जातिशब्दान्तात् नाम तादृशः शब्दः यस्य अन्ते जातिशब्दः भवेत्। प्रातिपदिकात् नाम जातिशब्दान्तात् प्रातिपदिकात् बन्धुनि वर्तमानात् नाम बन्धुर्थे यः वर्तमानः वर्तते शब्दः तस्मात् स्वार्थे छ प्रत्ययः स्यादित्यर्थः। स्वार्थे छ इति प्रत्ययो भवति इति। कथयति बन्धुशब्दः द्रव्यवाची इति वक्ष्यति। बन्धुशब्दः प्रकृते द्रव्यवाचकः वर्तते। कथयति तथा च बन्धुनि वर्तमानात् इत्यनेन जात्याश्रय द्रव्यलक्षकात् इति फलितम्। नाम जातिम् आश्रित्य यद्द्रव्यं भवति स्थितम् अथवा अस्मिन् लोके जातिम् आश्रित्य यद्द्रव्यं तिष्ठति तादृशद्रव्यलक्षकात् शब्दात्। सम्यक्। तत्र कः प्रत्ययः नाम छ इति प्रत्ययः भवति। सम्यक्। जातिशब्दान्तात् प्रातिपदिकात् स्वार्थे छ प्रत्ययः भवति। बन्धुः अर्थात् बन्धुः कश्चन तत्र द्रव्यत्वेन यदि गम्यमानः स्यात् इति। सम्यक्। इदानीं सूत्रस्य अर्थः अस्माभिः दृष्टः। अस्य उदाहरणं द्रष्टव्यं वर्तते। उदाहरणं तु यद्यपि साक्षात् तत्र मूले उक्तम् एव अस्ति, तस्य साधना कर्तव्या नाम सिद्धिः कर्तव्या वर्तते। कः च तस्य अर्थः भवति इति अन्ततः अस्माभिः सम्यक् तया ज्ञातव्यं वर्तते। उदाहरणं वर्तते ब्राह्मणजातीयः इति। समीचीनम्। अग्रे उच्यते ब्राह्मणत्वजात्याश्रयः व्यक्तिविशेषः इत्यर्थः। एवं खलु। ब्राह्मणेषु ब्राह्मणत्वं यद्भवति तद्ब्राह्मणत्वं तद्गतजातिः काचित् भवति। एवं खलु। तर्हि ब्राह्मणत्वजात्याश्रयः तस्याः जातेः आश्रयः नाम यस्मिन् सा जातिः तिष्ठति सः कः? सः कश्चन व्यक्तिविशेषः भवति इत्यर्थः। नाम इति अत्र अर्थः ज्ञातो भवति। समीचीनम्। ततः तत्र उदाहृतमस्ति खलु मूले ब्राह्मणजातीयः। तर्हि ब्राह्मणजाति इति शब्दात् तत्र छ प्रत्ययः भवति। ब्राह्मणजाति छ स्थाने ईयादेशः। ब्राह्मणजाति ईय। ततः ब्राह्मणजाति इत्यत्र विद्यमानस्य इकारस्य तत्र यस्य च इत्यनेन लोपे सति ब्राह्मणजात् ईय ब्राह्मणजातीय इति रूपं सिद्धं भवति। ततः सस्य ऋत्वविसर्गे सति ब्राह्मणजातीयः इति लभ्यते। अर्थस्तु उक्तः एव जात्याश्रयः व्यक्तिविशेषः। सम्यक्। ब्राह्मणः यः अस्ति सः जातिः न, तत्तु द्रव्यम् अथवा कश्चन वर्णः वेदे यः उक्तः। ब्राह्मणः वैश्यः, ब्राह्मणः क्षत्रियः वैश्यः शूद्रः। किञ्च तेषां च वर्णग्रहणत्वं तेषां गुणकर्मानुसारं। यदि तत्तद्वत्वं तेषु वर्तते तर्हि ते तत्तद्वत्वं भजन्ते।
तत्तद्वत्वं नाम ब्राह्मणत्वं वा क्षत्रियत्वं वा वैश्यत्वं वा शूद्रत्वं वा यदि तेषु वर्तते तर्हि ते ब्राह्मणाः क्षत्रियाः शूद्राः वैश्याः शूद्राः वा भवन्ति। एवं किल। यथा लोके दृश्यते अद्यत्वे भवन्तः लोके द्रष्टुं शक्नुवन्ति। वर्तमाने कश्चन मानवस्य समुदायः तादृशः दृश्यते यस्मिन् क्षत्रियत्वम् अस्ति, अतः ते क्षत्रियत्वेन व्यवह्रियमाणाः वर्तन्ते। एवं खलु। कुतः? क्षत्रियत्वाख्या जातिः तेषु वर्तते। अतः कश्चन समुदायः वर्तते, ब्राह्मणत्वं तेषु वर्तते, अतः ब्राह्मणाः इति ते व्यवह्रियमाणाः वर्तन्ते। कुतः? यतः तेषु ब्राह्मणत्वजातिः काचित् वर्तते। उभयोः गोत्रं समानं भवति कदाचित्। लोके पश्यामः, क्षत्रियाणामपि काश्यपगोत्रम् अथवा भारद्वाजगोत्रं दृश्यते, शूद्राणामपि दृश्यते, क्षत्रियाणामपि दृश्यते, वैश्यानामपि दृश्यते। तर्हि तस्य कः अर्थः? तस्य अयमर्थः, सर्वेषां पिता तु समानः आसीत्, ऋषिः समानः आसीत्, परन्तु अग्रे गत्वा कश्चन ब्राह्मणत्वं गृहीतवान्, कश्चन क्षत्रियत्वं गृहीतवान्, कश्चन वैश्यत्वं गृहीतवान्, कश्चन शूद्रत्वं गृहीतवान्। अतः वयं समानाः एव सर्वेपि ऋषीणां तत्र सन्तानभूताः भवामः। कर्मानुसारं स्वकीयं वर्णं वयं परिवर्तयितुं शक्नुमः। तथा समाजे दृश्यते, साक्षात् प्रमाणमेव अस्ति। समीचीनम्। अग्रे उच्यते तदेव ब्राह्मणत्वजात्याश्रयो व्यक्तिविशेषः इत्यर्थः। यद्यपि मया किञ्चित् अत्र अतिरिक्तम् उक्तं, सः अत्रत्यः विषयः न, परन्तु केचन सम्प्रदाय अनुरोधेन वर्णव्यवस्थां जातिव्यवस्थां मन्वानाः यः यज्जातित्वं प्राप्तवान् वर्तते सः तज्जातीयः एव वर्तते, जातित्वान्तरं गृहीतुं न शक्नोति इति या दुष्टा रूढिः अद्य आरब्धा वर्तते, तत्तु न युज्यते। आनुवांशिकवर्णव्यवस्था तत्र न भवति। तत्र अस्माकं कर्मानुसारमेव आनुवांशिकवर्णव्यवस्था अथवा तत्तत् जातित्वग्रहणं सम्भवति इति भावः। अस्तु, अग्रे उच्यते ब्राह्मणजातिः शोभना इति। नाम प्रत्युदाहरणविषये एषा चर्चा क्रियमाणा अस्ति। मूले पश्यामः। बन्धुनि किम् इत्युच्यते। ब्राह्मणजातीयः इति तु बन्धुर्थे एव भवति इति। ब्राह्मणजातिः शोभना इति तत्र उच्यते। ब्राह्मणत्वजातिरित्यर्थः। पश्यन्तु, पूर्वं तु भेदः कः? नाम ब्राह्मणत्वजात्याश्रयः व्यक्तिविशेषः। बन्धुशब्दात् तत्र व्यक्तिविशेषः गृह्यते अथवा द्रव्यविशेषः गृह्यते। एवं किल। तदेव उक्तं खलु तत्र। तथा च बन्धुनि वर्तमानात् इत्यनेन जात्याश्रयद्रव्यलक्षकात् इति फलति इति। समीचीनं। तर्हि ब्राह्मणत्वजात्याश्रयः व्यक्तिविशेषः इत्यस्मिन् अर्थे एव तत्र जातिशब्दात् च प्रत्ययः। यत्र तु केवला ब्राह्मणत्वम् इत्याख्या जातिरेव उच्यमाना वर्तते, तत्र तु अयं च प्रत्ययः न, तत्र तु ब्राह्मणजातिः इत्येव वक्तव्यं। ब्राह्मणजातिः इत्यस्य अर्थं पश्यन्तु। नाम द्रव्यविशेषः जातिः न, ब्राह्मणत्वजातिः इत्यर्थः। एवं खलु। नाम येषु ब्राह्मणेषु ब्राह्मणत्वं वर्तते सा जातिः, तादृशजातिः अत्र ब्राह्मणजातिः इति शब्देन अस्माभिः ज्ञातव्यं भवति इति भावः। समीचीनम्।
अग्रे कथयति बध्यते नाम बन्धुशब्दस्य अर्थं कथयन्नस्ति नाम बन्धुशब्दात् बहुद्भिः अत्र किं ग्राह्यं तद् कथयन्नस्ति बध्यते बध्यते ब्राह्मणत्वादिजातिर्व्यज्यते बध्यते अर्थात् ब्राह्मणत्वादिजातिर्व्यज्यते अस्मिन् इति बन्धुशब्दस्य व्युत्पत्तिः एषा किं तद् द्रव्यम् एवं खलु अर्थात् जातित्वस्य कश्चन आधारविशेषः तच्च द्रव्यं सः बन्धुशब्दवाच्यः अत्र वर्तते सम्यक् एवमेव तद् नाम सजीवेषु एव एतादृशजातित्वधर्मः भवितुमर्हति इति नास्ति घटे घटत्वं पाषाणे पाषाणत्वम् अथवा पाषाणजातिः घटजातिः इत्येवं रीत्या ताः जातयः अपि अस्माभिः अवगन्तव्याः अग्रे कथयति श्रृ स्पृ स्निः इत्यादिना अधिकरणे उप्रत्ययः नाम बन्धधातोः तत्र अधिकरणार्थकः उप्रत्ययः अत्र वर्तते बन्धु इति शब्दे एवं किल श्रृ स्पृ स्निः प्रायः औणादिकमिदं सूत्रम् अग्रे कथयति तदाह जातेर्व्यञ्जकं द्रव्यं बन्ध्विति मूले सर्वान्ते नाम उदाहरणादिकं प्रदाय ततः अनन्तरं तत्र कथितवान् किं जातेर्यद्व्यञ्जकं द्रव्यं भवति नाम तत्र जातिः व्यज्यते जातेः भानम् अथवा ज्ञानं भवति येन तादृशं द्रव्यम् अत्र बन्धुशब्दवाच्यं वर्तते नाम बन्धुशब्दस्य सः अर्थः अत्र ग्राह्यः तदेव यथा ब्राह्मणत्वम् अहं ब्राह्मणः अस्मि मयि ब्राह्मणत्वं वर्तते तर्हि ब्राह्मणत्वाश्रयः अहं ब्राह्मणः वर्ते इति भावः अतः ममार्थे गम्यमाने अर्थात् बन्धन्यर्थे गम्यमाने तत्र अस्माभिः अयं छप्रत्ययः अवगन्तव्यः इति भावः एवं खलु ततः अग्रे कथयति आप्तपर्यायस्तु बन्धुशब्दः नेह गृह्यते आप्तार्थे अपि अयं बन्धुशब्दः प्रयुज्यते वाङ्मये परन्तु सः शब्दः अत्र न गृह्यते कथयति बन्धुनि इति नपुंसकनिर्देशादिति भावः आप्तपर्यायः यदि स्यात् तर्हि जात्यन्ताच्छ बन्धौ इति कथयति स्म परन्तु तथा न उक्तं जात्यन्ताच्छ बन्धुनि इत्येव तत्र उक्तं वर्तते एवं खलु ततः तत्र अस्मिन् सूत्रे एतावानेव विशेषः भवति इदानीम् अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते अग्रे च सूत्रं वर्तते एवं स्थानान्ताद्विभाषासस्थानेनेति चेत् इति तत्र सस्थानेन नाम आदौ वयं व्याख्यायां प्रवेशादपि पूर्वम् अस्य पदच्छेदं पश्यामः स्थानान्तात् इति पञ्चम्यन्तं पदं भवति पञ्चमी विभक्तेः एकवचनान्तम् इदं पदं भवति ततः सस्थानेन इति तृतीयान्तं भवति तृतीयाविभक्तेः एकवचनान्तं भवति नैव द्वितीयं पदं तु सूत्रे वर्तते विभाषा प्रथमान्तं भवति प्रथमाविभक्तेः एकवचनान्तं तदनन्तरं सस्थानेन इति तृतीयान्तं भवति तृतीयाविभक्तेः एकवचनान्तं ततः इति अव्ययपदं भवति ततः चेत् इत्यपि अव्ययपदमेव भवति समीचीनं ततः प्रकृते सूत्रस्य अर्थः अस्माभिः द्रष्टव्यः वर्तते अनुवृत्तिं पश्यामश्चेत् जात्यन्ताच्छ बन्धुनि इत्यस्मात् सूत्रात् छ प्रत्ययः अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते अधिकाराः अत्र लभ्यन्ते
आम् महाविभाषा अत्र सम्बध्यते वा न वा इति एतदर्थम् अस्माभिः गतसूत्रे महाभाष्ये येषां प्रत्ययानां परिगणनं दृष्टं वर्तते तेषु तस्मिन् परिगणने कदाचित् अयं प्रत्ययोऽपि नास्ति वा इति अवधानम् अवश्यं कुर्वन्तु। अस्तु, सूत्रार्थः उच्यते। सस्थानेन तुल्येन चेत् स्थानान्तम् अर्थवदित्यर्थः। सूत्रस्य अर्थः इतोपि स्फुटतया ज्ञातव्यः इति कृत्वा व्याख्या आश्रयणीया। सः कथम् अन्येषां शब्दानां विषये सन्नियोजनं कुर्वन्नस्ति कथयति। सस्थानेन इति आदौ अत्र विग्रहः अपि द्रष्टव्यः खलु। विग्रहः न दृष्टः। अस्तु, विग्रहं वदामि। स्थानान्तात् इति प्रथमं पदं वर्तते। तस्य विग्रहः कथं? स्थानशब्दः अन्ते यस्य सः स्थानान्तः, तस्मात् स्थानान्तात्। समीचीनं। सस्थानेन इत्यस्य विग्रहं पश्यामः। समानं स्थानं यस्य तत् सस्थानं तेन सस्थानेन इति तृतीयान्तम् इदं। तत्तु उक्तमेव। अस्तु, इदानीं व्याख्यातारं पश्यामः। कथयति सस्थानेन इत्यस्य विवरणं तुल्येन इत्यर्थः। तुल्येन तावदेव, यतोहि समानं स्थानं यस्य इत्युक्तं खलु, नाम तुल्यता अत्र विवक्षिता वर्तते। कथयति इति शब्दात् अर्थवदिति लभ्यते। सूत्रे सस्थानेन इति यः शब्दः पठितः तत्र, तस्मात् अर्थवत् इत्यस्य अर्थस्य ग्रहणं भवति इति भावः। ततः अग्रे तत्र सूत्रार्थं व्याख्याता लिखन् अस्ति। तुल्यरूपेण अर्थेन यदि स्थानान्तं शब्दस्वरूपम् अर्थवद् भवति, एवं खलु। नाम तुल्यरूपेण अर्थेन, न तुल्यरूपार्थः कश्चन वर्तते, तेन यदि स्थानान्तं किञ्चन शब्दस्वरूपं वर्तते अथवा प्रातिपदिकं वर्तते, तदेव कथयन् अस्ति। स्थानान्तं शब्दस्वरूपम् अर्थवद् भवति, अर्थवत्वं प्राप्नोति, तदा नाम यदि एतावता यदि इति आरभ्य एव कश्चन विषयः उक्तः। अग्रे कथयति तदा स्थानान्तात् छो वा स्यादित्यर्थः। तदा तत् स्थानान्तं यत् प्रातिपदिकं वर्तते अथवा स्थानान्तं यत् शब्दस्वरूपं वर्तते, तस्मात् शब्दस्वरूपात् छ इति प्रत्ययः भवति इति अस्य सूत्रस्य अर्थो भवति इति भावः। मूले तु सस्थानेन तुल्येन चेत् स्थानान्तम् अर्थवदित्यर्थः। अर्थवद् भवति, परन्तु ततः तत्र छ प्रत्ययः अपि भवति इति भावः अस्मिन्नेव अर्थे इति। तादृश अर्थवतः स्वार्थे अयं प्रत्ययः इति। एवं किल। नाम स्थानान्तेन तुल्यार्थे नैव सस्थानेन नाम तदेव सस्थानेन तुल्यार्थे स्थानान्तशब्दोऽपि यदि भवति तर्हि सस्थानम् इत्यस्य अर्थस्तु दृष्टः एव खलु, तुल्य इति। अस्तु, उदाहरणे इतोपि स्पष्टीभविष्यति। यदि इतोपि संशयः सूत्रस्य अर्थे अस्माकम् अस्ति तर्हि वयम् उदाहरणानि पश्यन्तः अथवा साधयन्तः अथवा उदाहरणानि दृष्ट्वा पुनः सूत्रस्य चिन्तनं, सूत्रार्थस्य चिन्तनं यदि करिष्यामः, विषयः स्पष्टः भविष्यति। यद्यपि विग्रहादिकं यदि अस्माभिः सुष्ठु अत्र कृतं वर्तते, ज्ञातं वा वर्तते, तर्हि तु अत्र समस्या एव न स्यात् इति चिन्तयामि। तथापि उदाहरणानि दृष्ट्वा विषयः स्पष्टतां यास्यति। उदाह्रियते पितृस्थानीय इति। मूले पश्यामः। पित्रा तुल्यः पितृस्थानीयः सस्थानेन इति उक्तं खलु। सस्थानेन नाम तत्र तुल्येन
तर्हि केन तुल्यः? तर्हि उदाहरणे तत्र पित्रा इति स्वीकृतं। पित्रा तुल्यः पितृस्थानीयः। कथयति अग्रे, स्थानं पूज्यत्वादिपदम् इति। नाम स्थानशब्देन अत्र पूज्यत्वाद्यर्थः ग्राह्यः, सम्माननीयः, पूज्यः। कथयति पितृस्थानमेव स्थानं यस्य इति बहुव्रीहिः। एवं खलु, पितृस्थानमेव स्थानं यस्य, तत्र एवं रीत्या बहुव्रीहि समासः भवति। पितृस्थान इति शब्दः यः भवति तस्मात् शब्दात् प्रकृते छप् प्रत्ययः भवति। स्थानान्ताद् विभाषा सस्थानेन इति चेत् इत्यस्मिन् अर्थे। तर्हि पितृस्थान छ स्थाने ईयादेशः भवति। पितृस्थान ईय पितृस्थान इत्यत्र नकारोत्तरवर्ती यः ईकारः वर्तते तस्य ईकारस्य लोपः भवति। पितृस्थान ईय पितृस्थानीया इति रूपं सिद्धं भवति। विभाषा इत्युक्तं विकल्पेन, अतः पक्षे पितृस्थानः इत्यपि स्यात्। अस्तु, पश्यामः अग्रे। आदौ पितृस्थानीयः इत्यस्य अर्थं किं कथयति? पितृनिष्ठपूज्यत्वात् नैव, पितृनिष्ठपूज्यत्वादितुल्यपूज्यत्वादिमान् इत्यर्थः। एवं खलु, पितृनिष्ठपूज्यत्वादितुल्यपूज्यत्वादिमान् नाम यथा पितृनिष्ठं भवति किं? पूज्यत्वम्। अयं पिता अस्ति, एषः पूज्यः वर्तते इति भावः यथा पितरि भवति, तद्वत् अयमपि पूज्यः यदि वर्तते तर्हि तत्र पितृस्थानीयः इति वक्तुं शक्नुमः, अथवा सः प्रयोगः तत्र युज्यते इति भावः। छप् प्रत्ययः यस्मिन् पक्षेन भवति तस्मिन् पक्षे तत्र पितृस्थानः इत्येव तत्र प्रयोगः भवति। तर्हि कथमत्र विग्रहः कथं कृतः अस्माभिः? पितुः इव स्थानम् अस्य इति। अत्र तु व्याख्यात्रा यः विग्रहः उक्तः कः? पितृस्थानमिव स्थानं यस्य। तर्हि अत्र बहुव्रीहि समासः उष्ट्रमुखमिव मुखं यस्य इत्यनेन वक्तुं शक्येत किं? नाम इत्यत्र सप्तम्यपमानपूर्वपदस्योत्तरपदलोपश्च सप्तम्यपमानपूर्वस्योत्तरपदलोपश्च इत्यनेन समासः वक्तव्यः वा? तर्हि यतः पूर्वखण्डः यः वर्तते पितृस्थान, तर्हि तत्र विद्यमानस्य स्थान इत्यस्यापि लोपः भवति यदि बहुव्रीहिः अत्र आश्रयणीयः। यदि तु पित्रा तुल्यः इत्येव विग्रहः, अथवा पितुः इव स्थानम् अस्य इत्येव विग्रहः क्रियेत, तर्हि तत्र तु पितृस्थान इति साक्षात् एव शब्दः लप्स्यते। तस्मात् शब्दात् छप् प्रत्यये सति पितृस्थानीय इति प्रयोगस्यापि सिद्धिः भवति इति भावः। सम्यक् अग्रे उच्यते। सस्थानेन इति किं? मूले प्रत्युदाहरणमुक्तं खलु। तत्र सस्थानेन इति पदम् उक्तं खलु, तस्य प्रयोजनं नाम अत्र पदप्रयोजनं किम् अस्ति तद्विषये उच्यमानं वर्तते। गोः स्थानम् इत्युच्यते। व्याख्याता कथयति गमान्निवासः इत्यर्थः। नाम प्रकृते अस्य अर्थः कः इति चेत् गमान्निवासः इति। अग्रे कथयति अत्र तुल्यत्वात् प्रतीतेर्नच्छः इति। नैव, तुल्यत्वाप्रतीतेः, तुल्यत्वात् इति न, तुल्यत्वाप्रतीतेः नाम अत्र तुल्यत्वस्य प्रतीतिरेव नास्ति। एवं खलु, गोस्थानमिव स्थानं यस्य। यद्यपि कदाचित् तत्रापि तुल्यत्वविवक्षा कदाचित् कर्तुं शक्येत, परन्तु प्रकृते तथा प्रसङ्गः न विवक्षितः वर्तते। यथा उदाहरणे अस्माभिः अर्थः विवक्षितः, तद्वद् अर्थः अत्र अस्मिन् प्रत्युदाहरणे न विवक्षितः वर्तते। एवं खलु, अतः प्रकृते छप्रत्ययोऽपि न भवति इति भावः।
किम् अग्रे कथयति किमेत्यङं व्ययघानां द्रव्यप्रकर्षे इत्युत्तरसूत्रं प्रसङ्गात् पूर्वमेव व्याख्यातम्। नाम स्थानान्ताद् विभाषा सस्थानेनेति चेत् इत्यतः साक्षात् अनन्तरं विद्यमानं यत् सूत्रं वर्तते किमेत्यङं व्ययघानां द्रव्यप्रकर्षे इति तत्तु अस्माभिः तरप्तमपोः पठनवेलायां पूर्वमेव व्याख्यातं वर्तते इति। सम्यक्। अग्रे इतोपि तत्र सूत्रं भवति अमुचच्छन्दसि इति तु वैदिकप्रक्रियायां व्याख्यास्यते। अमुचच्छन्दसि इति यत् सूत्रं वर्तते तस्य सूत्रस्य अत्र व्याख्यानं न भविष्यति, यतोहि वैदिकः विषयः सः अथवा छान्दसः विषयः अस्ति सः, अतः तत्रैव तस्य व्याख्या करिष्यते इति भावः। सम्यक्। ततः आम्, इदानीम् अग्रिमं सूत्रं दशमं सूत्रमासीत् स्थानान्ताद् विभाषा सस्थानेनेति चेत्। एकादशं सूत्रं तत्र वर्तते अनुगादिनष्ठक्। नाम अग्रिममेव सूत्रम् अस्माभिः यत् पठनीयं वर्तते तद् वर्तते एवम् अनुगादिनष्ठक् इति। प्रकृते द्वे पदे स्तः अनुगादिनः इति एकं पदं भवति, ठक् इति च अपरं पदं भवति। ठक् इति तु विधीयमानं प्रथमान्तं भवति। समीचीनम्। अतः प्रकृते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते च ये अधिकाराः वर्तन्ते ते अधिकाराः अत्र लभ्यन्ते। व्याख्याता कथयति स्वार्थे इति शेषः। नाम सूत्रे यावत् पदम् अपेक्षितं तावदेव योजयित्वा सूक्ष्मतया सूत्रार्थः कर्तुं शक्यते। एवं खलु। नाम अनुगादिनः, नाम अनुगादिन् इति यः शब्दः वर्तते तस्मात् शब्दात् स्वार्थे ठक् प्रत्ययः भवति इति अस्य सूत्रस्य अर्थः भवति। सूत्रे एव सूत्रार्थः सन्निहितः वर्तते वस्तुतः। अग्रे कथयति आमादयः प्राङ्ञटः इत्युक्तेः ठगादयः नित्याः एव प्रत्ययाः इति। नाम अनुगादिनष्ठक् इत्यत्र ये ठगादयः वर्तन्ते, ठगादयः इत्यतः आरभ्य विहिताः वर्तन्ते तद्विषये अस्ति उच्यमानः। नाम आमादयः प्राङ्मयटः, तदेव अधुनैव सूत्रं स्मृतं खलु। किमेत्यङं व्ययघातां द्रव्यप्रकर्षः, एवं खलु। ततः नाम प्राङ्मयटः, मयटविधायकं सूत्रम् अग्रे आगमिष्यति। तत् प्रकृतवचने मयट् इति इत्युक्तेः ठगादयः नित्याः एव प्रत्ययाः। पूर्वं परिगणनं कृतमस्ति, इदं भाष्यकारेण यत् परिगणनं कृतं वर्तते तत् स्मारयन् अस्ति। नाम नित्यतया एव प्रत्ययाः भवन्ति, अत्र पक्षे वाक्यं न भवति इति भावः। कुतः? प्रयोगाभावात् अथवा अनभिधानात्। अग्रे उच्यते अनुगादीति। इदं तु प्रत्युदाहरणविषये अस्ति उच्यमानं, परन्तु ततः पूर्वं किम् उक्तं? नैव प्रत्युदाहरणं नास्ति, तत्तु अग्रे अस्ति। अस्मिन् सूत्रे तु उदाहरणमिदमेव वर्तते। किम्? अनुगादी। कथयति अनुगदति इति अनुगादी इति। तर्हि तत्र कथयति सुप्यजातोऽणिनिस्ताच्छिल्ये इत्यनेन णिनिः प्रकृतिप्रदर्शनमिदं। सुप्यजातोऽणिनिस्ताच्छिल्ये इत्यनेन सूत्रेण णिनिप्रत्ययः भवति, तस्य इ इति अवशिष्यते। क्व अस्ति अयन्नि? अस्मिन् शब्दे वर्तते अनुगादिन् इत्यत्र वर्तते नान्तं। तत् कथयति ठको नित्यत्वात् सः एव इति
अश्वपदविग्रहप्रदर्शनम् इति। स एव आनुगादिकः इति मूले उक्तं खलु। नाम अयं ठक् यः वर्तते सः नित्यः वर्तते, विकल्पेन न भवति। अतः पक्षे अत्र वाक्यम् अपि न सम्भवति। अतः तत्र स एव आनुगादिकः, अत्र आनुगादिन् इति शब्दः भवति मूलतः। तस्मात् प्रकृते एतेन सूत्रेण एव अनुगादिनष्ठक् ठक् इति प्रत्ययः भवति। अस्य च ठकः इकादेशः भवति, अनुगादिन् इक। तदनन्तरं यस्य इत्यनेन टेर् लोपः भवति, तदेव व्याख्याता अग्रे कथयन्नस्ति। न स्तद्धिते इति टेर् लोपः, नाम एतेन टेः लोपे सति अनुगाद् इक अनुगादिक इति लभ्यते। ततः सुप्रत्ययः नाम विभक्तिकार्ये कृते, सस्य ऋत्वे विसर्गे कृते तत्र अनुगादीः नैव अनुगादिकः इति प्रयोगः तत्र सिद्धः भवति। कथयति अग्रे, इह क्रमेण च स्त्रियाम् इति अणिनुणः इति च सूत्रद्वयं पठितं कृदाधिकारे व्याख्यास्यते इति। इतः अग्रे अत्र सूत्रद्वयम् इतोपि वर्तते। किं? स्त्रियाम् इति एकम्, अणिनुणः इति च अपरम्। एतत् सूत्रद्वयं यत् अत्र पठितं वर्तते, नाम अष्टाध्याय्यां, तद् कृदधिकारे, नाम कृत्सु कृदन्तेषु वयम् अग्रे व्याख्यास्यामः। सद्यः तु अत्र तेषां कृद्रहितं भिन्नमेव प्रयोजनं नास्ति। अतः अत्र वयं तत् सूत्रद्वयं न कथयिष्यामः। अतः पञ्चमाध्यायस्य तत्र अस्य प्रकरणस्य, नाम पञ्चमाध्यायस्य चतुर्थपादस्य इतः अग्रे विद्यमानं सूत्रद्वयम् अग्रे एव पठिष्यते। किञ्च तत् स्त्रियाम् अणिनुणः इति च। सम्यक्। अस्तु, उदाहरणम् एकमेव उदाहरणं खलु। अनुगादिन् ठक् कित्वातादिवृद्धिः, अनुगादिन् इक, तदनन्तरम् अनुगादिन् इत्यत्र इन् इति यः भागः वर्तते तस्य नस्तद्धित इत्यनेन लोपः भवति, न अनुगादिकः इति रूपम् अस्माभिः साधितमेव इति। एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रम् अत्र पठामः। अग्रे च सूत्रं भवति विसारिणो मत्स्ये इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे प्रथमं पदं भवति विसारिणः, पञ्चम्यन्तम् इदं भवति। पञ्चमीविभक्तेः तत्र एकवचनान्तं भवति। मत्स्ये, मत्स्ये इति षष्ठ्यन्तं भवति। षष्ठीविभक्तेः एकवचनान्तं भवति। किमुच्यते अग्रे? अण स्यात्, मूले तावदेव उक्तम्। पश्यामः। कथयति अणिनुणः इति पूर्वसूत्रात् अणित्यनुवर्तते। सम्यक्। यत् सूत्रम् अत्र न प्रकरणान्तरे व्याख्यातं वर्तते, तस्मात् सूत्रात्, अर्थात् अणिनुणः इत्यस्मात् सूत्रात् प्रकृते अण् इत्यस्य अनुवर्तनं भवति। कथयति तदाह अण् स्यात् इत्यर्थः। मूले पश्यन्तु। अण् स्यात् नाम विसारिन् इति यः शब्दः वर्तते, इत्येतस्मात् शब्दात् मत्स्यार्थे गम्यमाने, एवं खलु, तत्र अण् इति प्रत्ययो भवति इति भावः। तर्हि तत्र कथयति अग्रे व्याख्याता, मत्स्ये विद्यमानात् विसारिन् शब्दात् स्वार्थे अण् स्यादित्यर्थः इति सूत्रस्य अर्थं कृत्वा व्याख्याता अस्माकं कृते प्रदत्तवान् अस्ति। मत्स्यविद्यमानात् विसारिन् शब्दात्, नाम विसारिन् योऽयं शब्दः मत्स्यार्थे उच्यमानः भवति। स्वार्थे कण् स्यात्, नाम कण् इति न अण्, स्वार्थे अण् प्रत्ययः स्यात्, नाम स्वार्थिकः एव अण् प्रत्ययः अत्र स्यादित्यर्थः। एवं किल। तर्हि उदाहरणं पश्यामः। उदाहरणं वर्तते वैसारिणः इति।
कथं विग्रहः अस्य वैसारिणः इत्यस्य प्रयोगस्य इति चेत् विचरणं वैसारिणः इत्यस्य वस्तुतः अर्थः कः? विचरणं सञ्चलनं वा कुर्वन्ति अथवा करोति यः मीनः, एवं खलु, सः अत्र वैसारिणपदवाच्यः वर्तते इति भावः। प्रकृते तदेव विसारी एव इति विग्रहः क्रियते। ततश्च विसारिन् नाम विसारी इत्यत्र मूलशब्दः इन्नन्तः वर्तते। विसारिन् इत्यवस्थायाम् अण इति स्थितिः भवति मानव। तदनन्तरं यस्य च इत्यनेन इन् इत्यस्य लोपः क्रियते। वैसार् अ एवं किल, नैव वैसारन् कः प्रत्ययः कृतः? अण् इति प्रत्ययः कृतः खलु। वैसारिन् अ न स्तभ्यते इत्यनेन टिलोपः प्राप्तः, परन्तु इनण्यनपत्ये इत्यनेन प्रकृतिभावः भवति। तदेव व्याख्याता कथयन् अस्ति, इनण्यनपत्ये इति प्रकृतिभावात् टिलोपो नाम इनण्यनपत्ये इत्यनेन प्रकृतिभावः यदा जातः भवति तत्सामर्थ्यात् न स्तभ्यते इत्यस्य सूत्रस्य तत्र प्रवृत्तिः न भवति। अतः विसारिन् विसारिण ततः णत्वं भवति। विसारिण सुप्रत्ययः सस्य ऋत्वे विसर्गे सति विसारिणः इति प्रयोगः तत्र साधितो भवति। एवं खलु इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अस्माभिः विशिष्टं किञ्चन सूत्रम् अग्रे पठनीयं वर्तते। महती व्यवस्था असकृतप्रयुज्यमाना च काचित् व्यवस्था अस्माभिः पठनीया वर्तते। तदर्थं किं कथयति? इनण्यनपत्यात् इनण्यनपत्ये इति प्रकृतिभावात् टिलोपो न सङ्ख्यायाः इत्यतः इदानीम् आरब्धं सूत्रमिदं। सूत्रं वर्तते एवं: सङ्ख्यायाः क्रियाभ्याः वृत्तिगणने कर्तृसुच् इति। ततः सूत्रस्य अर्थः तत्र ज्ञातः, परन्तु अत्र सन्ति अन्येपि विचाराः। व्याख्यात्रा तु उक्तं किम्? अभ्यासवृत्तिशब्देन यदि द्वितीयादिप्रवृत्तिर्गृह्यते तदा चतुर्वारं पाकप्रवृत्तौ तिः प्रचति इति स्यादिति आह अभ्यावृत्तिः। परन्तु सङ्ख्यायाः क्रियाभ्याः वृत्तिगणने कर्तृसुच् इत्यस्य सूत्रस्य पदच्छेदः आदौ अस्माभिः द्रष्टव्यः। अहं तु साक्षात् सूत्रार्थमेव प्रविष्टवान्। पदच्छेदं पश्यामः, पदपरिचयम् आदौ प्राप्नुमः। सङ्ख्यायाः इति पदं तत्र पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। क्रियाभ्याः वृत्तिगणने इति तु सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। कृत्वसुच इति प्रथमान्तं भवति। तर्हि तत्र क्रियाभ्याः वृत्तिगणने इत्यस्य अर्थः द्रष्टव्यः अस्माभिः, एवं किल? व्याख्याता तु अस्य अर्थं वा विग्रहं वा कथयेत् कदाचित्, परन्तु वयं स्वयम् अस्य आदौ विग्रहं चिन्तयामः। क्रियाभ्याः वृत्तिगणने इत्यस्य क्रियायाः अभ्यावृत्तिः क्रियाभ्यावृत्तिः तावदेव। षष्ठीतत्पुरुषसमासो भवति। एवं खलु? तत्र वृत्तिः अर्थात् वर्तनम्, एवं किल? क्रियाभ्याः वृत्तिगणने तर्हि तत्र अभ्यावृत्तिः वर्तते वस्तुतः। क्रियायाः आभृत्तिः अभ्यावृत्तिः, क्रियाभ्यां वृत्तिः अपि अभ्यावृत्तिः।
इति उच्यते। परन्तु अभ्यावृत्तिर्नाम कः इत्यत्र खलु विचारः कर्तव्यः वर्तते। तद्विषये वयम् अग्रिमे पाठे अत्र चिन्तनं करिष्यामः। अद्यतनपाठे तावत् अस्य पदच्छेदादिकमेव सूत्रस्य अस्माभिः दृष्टं वर्तते। अत्र अनुवृत्तिविचारः सूत्रार्थविचारश्च सर्वं सुष्ठु विधाय उदाहरणानि अपि द्रष्टव्यानि वर्तन्ते। अद्यतनपाठम् अत्रैव उपसंहृत्य अत्रैव विरमामः। मुनित्रयीन् नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु स्वार्थिकप्रकरणस्यास्य अस्माकं क्रमे एषः अष्टमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।